प्रसेनानी शूरो अग्रे रथानाम् गव्यन्नेति हर्षते अस्य सेना भद्रान् कृण्वन्निन्द्रहवान् सखिभ्य आसोमो वस्त्रारभसानि दत्ते प्रते धारामसुमतिरसृघ्रन्वारञ्जत्पूतो अत्येष्यव्यम् पवमानपवसेधामगोनाम् जनजन् सूर्यमपिन्मो अर्कैः प्रगायताभ्यच्चामदेवान् सोमम् हिनोतमहते धनाय स्वादुपवतामतिवारमव्यमासीदतु कलशम् देव इन्दुः प्रहिन्वानो जनितारोदस्यो रथो न वाजम् स निषन्नयासीत् इन्द्रम् गच्छन्नायुधा संशिशानो विश्वा वसुहस्तयो रादधानः तक्षद्यदि मनसो वेनतो वाग्ज्येष्ठस्य धर्मम् द्युक्षोरनीके आदिमाजन्वरमावावशानाजुष्टम् पतिम् कलशे गाव इन्दुम् शाखमुक्षो मर्जयन्तः स्वसारोदशधीरस्य धीतयो धनुत्रीः हरिपर्यग्रवज्जा सूर्यस्य द्रोणन्ननक्षे अत्यो न वाजे अधियदस्मिन् वाजिनी वशुभः स्पर्धन्ते धियः सूर्येण विशाखा अपो वृणानः पवते कबीजान् व्रजन्न पशुवर्धना जमन्मा इन्दुर्वाजी पवते गोन्यो घाजिन्द्रे सोमः सहजिन्वन्वदाय हन्ति रक्षो बाधते पर्यरातिम् वरिवस्पृण्वन् वृजनस्य राजा अयापवापवस्वैनावसूनिमांश्चत्व इन्दो सरसि प्रधन्वा व्रध्नश्चिद्यस्य वातो न जूतिम् पुरुमेधाश्चित्तकवेन रन्धात् महत्तत्सोमो महिषश्चकारापाम् यद्गर्भो वृणीत देवान् अदधादिन्द्रे पवमानवो योजनजत्सूर्येज्यो